एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। हरिः ओं श्रीनारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। हरिः ओं महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। हरिः ओं श्री सरस्वत्यै च विद्महे विद्याधात्री च धीमहि तन्नो वाणी प्रचोदयात्। हरिः ओं श्रीरामदूताय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्। हरिः ओं श्रीतत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। नानासुगन्धिपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिं मया दत्त्वा गृहाणां च परमेश्वरः। ॐ भूर्भुवः स्वः सर्वेभ्यो देवेभ्यो नमः सर्वदेवी देवताभ्यो नमः। आरारतिकदीपं दर्शयामि मन्त्रपुष्पाञ्जलिं च समर्पयामि। श्रीभगवते साम्ब सदाशिवाय नमः। श्री हनुमन्तलाल देव।